नारायणीयं दशकं 96। त्वं हि ब्रह्मैव साक्षात् परमुरुमहिमन्नक्षराणामकारः तारो मन्त्रेषु राज्ञां मनुररसि मुनिषु त्वं भृगुर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनतेयो नागानामस्यनन्तः सुरसरिदपि च स्रोतसां विश्वमूर्ते ब्रह्मण्यानां बलिस्त्वं क्रतुषु च जपयज्ञोऽसि वीरेषु पार्थो भक्तानामुद्धवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वं नास्यन्तस्त्वद्विभूतेर्विकसदतितशयं वस्तु सर्वं त्वमेव त्वं जीवस्त्वं प्रधानं यदिह भवदृते तन्न किञ्चित् प्रपञ्चे धर्मवर्णाश्रमाणां श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन्तो तर्विरागे विकसति शनकै सञ्त्यजन्तो लभन्ते सत्ता स्फूर्ति प्रियत्वात्मकमखिल पदार्थेषु भिन्नेषु भिन्नं निर्मूलं विश्वमूलं परममहमिति तद्विबोधं विशुद्धं ज्ञानं कर्माभिभक्तिश्रितयमिह भवत्प्रापकं तत्र तावत् निर्विण्णानामशेषे विषय इह भवेत् ज्ञानयोगेऽधिकारः सक्तानां कर्मयोगस्त्वयि विनिहितो ये तु नात्यन्तसक्ताः नाप्यत्यन्तं विरक्तास्त्वयि च धृतरसा भक्तियोगो ह्यामिषां ज्ञानं त्वद्भक्ततां वा लघुसुकृतवशान् मार्त्यलोके लभन्ते तस्मात् तत्रैव जन्मसृहयति भगवन्नाकगो नारको वा आविष्टं मातुं दैवात् भवजलनिधिपोतायिते मध्यदेहे त्वं कृत्वा कर्णधारं गुरुमनुगुणवातायितस्तारयेताः अव्यक्तं मार्गयन्तः श्रुतिभिरपि नयैः केवलज्ञानलुब्धाः क्लिश्यन्तेतीव सिद्धं बहुतरजनुषामन्त एवाप्नुवन्ति दूरस्थः कर्मयोगोऽपि च परमफलेनन्वयं भक्तियोगः त्वामूलादेव हृद्यस्त्वरितमयि भवत्प्रापको वर्धतां मे ज्ञानायैवाति यत्नं मुनिरपवदते ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वत्पादभक्तिं शरणमयति यस्तस्य मुक्तिः कराग्रे त्वद्ध्यानेऽपीह तुल्या पुनरसुकरता चित्तचाञ्चल्यहेतोः अभ्यासादासु शक्यं तदपि वसयितुं त्वत्कृपाचारुताभ्यां निर्विण्णः कर्ममार्गे खलु विषमतमे त्वत्कथान्तौ च गाढं जातश्रद्धोऽपि कामानयि भुवनपते नैव शक्नोमि हातुम् तद्भूयो निश्चयेन त्वयि निहितमना दोषबुद्ध्या भजंस्तान् उष्णीयां भक्तिमेव त्वयि हृदयगते मंशुनं क्ष्यन्ति सङ्गाः कच्चित् क्लेशार्जितार्थक्षयविमलमतिर्नुद्यमानो जनौघैः प्रागेवं प्राह विप्रो न खलु मम जनः कालकर्मग्रहवा चेतो मे दुःखहेतुस्तदिह गुणगणं भावयः सर्वकारी त्युक्त्वा शान्तो गतस्त्वां मम च कुरु विभो तादृशी चित्तशान्तिम् ऐलः प्रागुर्वशी प्रत्यति विवशमनः सेवमाना स्थिरं तां गाढं निर्विद्य भूयो युवति सुखमिदं क्षुद्रमेवेति गायन् त्वद्भक्तिं प्राप्य पूर्णः सुखतरमचर त्वद्वद्धूतसङ्घं भक्तोत्तं संक्रियामां पवनपुरपते हन्त मे रुन्धिरोगान् नारायण अखिलगुरो भगवन्नमस्ते सर्वं श्रीकृष्णार्पणमस्तु।